ॐ श्री दुर्गा देव्यै नमः। अथ ऋग्वेदोक्तं देवी सूक्तम्। ॐ अहमित्यष्टस्य सूक्तस्य वागाम्भृणी ऋषिः सच्चित्सुखात्मकः सर्वगतः परमात्मा देवता। द्वितीयाया ऋचो जगति शिष्टानां त्रिष्टुभछन्दः। देवी माहात्म्यपाठे विनियोगः। ध्यानम्। ॐ सिंहस्था शशिशेखरामरकरत् प्रख्यैश्चतुर्भिर्भुजैः शङ्खं चक्रधनुः शरास्सदधति नेत्रैस्त्रिभिः शोभिता। आमुक्ताङ्गदहारकङ्कणरणत् काञ्चीरणन्नूपुरा। दुर्गा दुर्गतिहारिणी भवतु नो रत्नोलसत्कुण्डला। देवी सूक्तम्। ॐ अहं रुद्रेभिर्वसुभिः सराम्यहमादित्यैरुतविश्वदेवैः। अहं मित्रावरुणो भा विभर्म्यहमिन्द्राग्नी अहमश्विनो भा। अहं सोममाहनसं विभर्म्यहं त्वष्टारमुतपूषणं भगम्। अहं दधामि द्रविणं हविष्मते सुप्राप्ये यजमानाय शृण्वते। अहं राष्ट्रे संगमनी वसूनां चिकितुषी प्रथमा यज्ञयानां। तां मा देवा व्यदधुः पुरुत्रा भूरिस्थात्रां भूर्व्यावेशयन्तीम्। मयासो अन्नमतियो विपश्यति यः प्रणीति य ईं शृणोत्युक्तम्। अमन्तवो मां त उपश्रियन्ति श्रुधी सुतश्रद्धिवं ते वदामि। अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः। यं कामयेतं तमुग्रं कृणोमि। तं ब्रह्माणं तं ऋषिं तं सुमेधाम्। अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे सर्वे हन्तवाऊ। अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेश। अहं सुवे पितरमस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे। ततो वितिष्ठे भुवनानुविश्वो तामुं द्यां वर्ष्मणोपस्पृशामि। अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा। परो दिवा पर एना पृथिव्यैतावती महीना सम्बभूव। इति ऋग्वेदोक्तं देवी सूक्तं सम्पूर्णम्। ॐ अहमित्यष्टस्य सूक्तस्य वागाम्भृणी ऋषिः सच्चित्सुखात्मकः सर्वगतः परमात्मा देवता। द्वितीयाया ऋचो जगति शिष्टानां त्रिष्टुभछन्दः। देवी माहात्म्यपाठे विनियोगः। ध्यानम्। ॐ सिंहस्था शशिशेखरामरकरत् प्रख्यैश्चतुर्भिर्भुजैः शङ्खं चक्रधनुः शरास्सदधति नेत्रैस्त्रिभिः शोभिता। आमुक्ताङ्गदहारकङ्कणरणत्
काञ्चीरणन्नूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोलसत्कुण्डला। देवी सूक्तम्। ॐ अहं रुद्रेभिर्वसुभिः सराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो भा बिभर्म्यहमिन्द्राग्नी अहमश्विनो भा अहं सोममाहनसं बिभर्म्यहं त्वष्टारमुतपूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राप्ये यजमानाय शृण्वते। अहं राष्ट्रे संगमनी वसूनां चिकितुषी प्रथमा यज्ञयानां तां मा देवाभ्यददुः पुरुत्रा भूरिस्थात्रां भूर्व्यावेशयन्तीं मयासो अन्नमतियो विपश्यति यः प्रणीति य ईं शृणोत्युक्तम् अमन्तवो मां त उपश्रियन्ति श्रुधी सुतश्रद्धिवं ते वदामि। अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः यं कामयेतं तमुग्रं कृणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधाम्। अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे सर्वे हन्तवाऊ अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेश। अहं सुवे पितरमस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे ततो वितिष्ठे भुवनानुविश्वो तामुं द्यां वर्ष्मणोपस्पृशामि। अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्यैतावती महीना सम्बभूव। इति ऋग्वेदोक्तं देवी सूक्तं सम्पूर्णम्। ॐ अहमित्यष्टस्य सूक्तस्य वागांभृणी ऋषिः सच्चित्सुखात्मकः सर्वगतः परमात्मा देवता। द्वितीयाया ऋचो जगति शिष्टानां त्रिष्टुभछन्दः देवी माहात्म्यपाठे विनियोगः। ध्यानम्। ॐ सिंहस्था शशिशेखरामरकरत् प्रख्यैश्चतुर्भिर्भुजैः शङ्खं चक्रधनुः शरास्सदधति नेत्रैस्त्रिभिः शोभिता। आमुक्ताङ्गदहारकङ्कणरणत् काञ्चीरणन्नूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोलसत्कुण्डला। देवी सूक्तम्। ॐ अहं रुद्रेभिर्वसुभिः सराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो भा बिभर्म्यहमिन्द्राग्नी अहमश्विनो भा अहं सोममाहनसं बिभर्म्यहं त्वष्टारमुतपूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राप्ये यजमानाय शृण्वते। अहं राष्ट्रे संगमनी वसूनां चिकितुषी प्रथमा यज्ञयानां तां मा देवाभ्यददुः पुरुत्रा भूरिस्थात्रां भूर्व्यावेशयन्तीं
मयाशो अन्नमतियो विपश्यति यः प्रणीति य ईं शृणोत्युक्तम् अमन्तवो मां त उपश्रियन्ति श्रुधी सुतश्रद्धिवं ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः यं कामयेतं तमुग्रं कृणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे सर्वे हन्तवाऊ अहं जनाय शमदं कृणोम्यहं द्यावा पृथिवी आविवेश अहं सुवे पितरमस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे ततो वितिष्ठे भुवनानुविश्वो तामुं द्यां वर्ष्मणोपस्पृशामि अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्यैतावती महीना सम्बभूव इति ऋग्वेदोक्तं देवी सूक्तं सम्पूर्णम्। ॐ अहमित्यष्टस्य सूक्तस्य वागांभृणी ऋषिः सच्चित्सुखात्मकः सर्वगतः परमात्मा देवता द्वितीयाया ऋचो जगति शिष्टानां त्रिष्टुभछन्दः देवी माहात्म्यपाठे विनियोगः ध्यानम् ॐ सिंहस्था शशिशेखरामरकरत् प्रख्यैश्चतुर्भिर्भुजैः शङ्खं चक्रधनुः शरास्सदधति नेत्रैस्त्रिभिः शोभिता आमुक्ताङ्गदहारकङ्कणरणत् काञ्चीरणन्नूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोलसत्कुण्डला देवी सूक्तम् ॐ अहं रुद्रेभिर्वसुभिः सराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो भा विभर्म्यहमिन्द्राग्नी अहमश्विनो भा अहं सोममाहनशं विभर्म्यहं त्वष्टारमुतपूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राप्ये यजमानाय शृण्वते अहं राष्ट्रे शङ्गमणि वसूनां चिकितुषी प्रथमा यज्ञयानां तां मा देवा व्यदधुः पुरुत्रा भूरिस्थात्रां भूर्व्यावेशयन्तीं मयाशो अन्नमतियो विपश्यति यः प्रणीति य ईं शृणोत्युक्तम् अमन्तवो मां त उपश्रियन्ति श्रुधी सुतश्रद्धिवं ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः यं कामयेतं तमुग्रं कृणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे सर्वे हन्तवाऊ अहं जनाय शमदं कृणोम्यहं द्यावा पृथिवी आविवेश अहं सुवे पितरमस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे ततो वितिष्ठे भुवनानुविश्वो
तामुं द्यां वर्ष्मणोपस्पृशामि। अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्यैतावती महीना सम्बभूव। इति ऋग्वेदोक्तं देवी सूक्तं सम्पूर्णम्। ॐ अहमित्यष्टस्य सूक्तस्य वागांभृणी ऋषिः सच्चित्सुखात्मकः सर्वगतः परमात्मा देवता। द्वितीयाया ऋचो जगति शिष्टानां त्रिष्टुभछन्दः देवी माहात्म्यपाठे विनियोगः। ध्यानम्। ॐ सिंहस्था शशिशेखरामरकरत् प्रख्यैश्चतुर्भिर्भुजैः शङ्खं चक्रधनुः शरास्सदधति नेत्रैस्त्रिभिः शोभिता। आमुक्ताङ्गदहारकङ्कणरणत् काञ्चीरणन्नूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोलसत्कुण्डला। देवी सूक्तम्। ॐ अहं रुद्रेभिर्वसुभिः सराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो भा बिभर्म्यहमिन्द्राग्नी अहमश्विनो भा अहं सोममाहनसं बिभर्म्यहं त्वष्टारमुतपूषणं भगम्। अहं दधामि द्रविणं हविष्मते सुप्राप्ये यजमानाय शृण्वते। अहं राष्ट्रे संगमनी वसूनां चिकितुषी प्रथमा यज्ञयानां तां मा देवा व्यदधुः पुरुत्रा भूरिस्थात्रां भूर्व्यावेशयन्तीं। मयासो अन्नमतियो विपश्यति यः प्रणीति य ईं शृणोत्युक्तम्। अमन्तवो मां त उपश्रियन्ति श्रुधी सुतश्रद्धिवं ते वदामि। अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः। यं कामयेतं तमुग्रं कृणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधाम्। अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे सर्वे हन्तवाऊ। अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेश। अहं सुवे पितरमस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे ततो वितिष्ठे भुवनानुविश्वो तामुं द्यां वर्ष्मणोपस्पृशामि। अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्यैतावती महीना सम्बभूव। इति ऋग्वेदोक्तं देवी सूक्तं सम्पूर्णम्। ॐ अहमित्यष्टस्य सूक्तस्य वागांभृणी ऋषिः सच्चित्सुखात्मकः सर्वगतः परमात्मा देवता। द्वितीयाया ऋचो जगति शिष्टानां त्रिष्टुभछन्दः देवी माहात्म्यपाठे विनियोगः। ध्यानम्। ॐ सिंहस्था शशिशेखरामरकरत्
प्रख्यैश्चतुर्भिर्भुजैः शङ्खं चक्रधनुः शरास्सदधति नेत्रैस्त्रिभिः शोभिता आमुक्ताङ्गदहारकङ्कणरणत् काञ्चीरणन्नूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोलसत्कुण्डला देवी सूक्तम् ॐ अहं रुद्रेभिर्वसुभिः सराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो भाविभर्म्यहमिन्द्राग्नी अहमश्विनो भा अहं सोममाहनसं विभर्म्यहं त्वष्टारमुतपूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राप्ये यजमानाय शृण्वते अहं राष्ट्रे शङ्गमनी वसूनां चिकितुषी प्रथमा यज्ञयानां तां मा देवा व्यदधुः पुरुत्रा भूरिस्थात्रां भूर्व्यावेशयन्तीं मयासो अन्नमतियो विपश्यति यः प्रणीति य ईं शृणोत्युक्तम् अमन्तवो मां त उपश्रियन्ति श्रुधी सुतश्रद्धिवं ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः यं कामयेतं तमुग्रं कृणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे सर्वे हन्तवाऊ अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेश अहं सुवे पितरमस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे ततो वितिष्ठे भुवनानुविश्वो तामुं द्यां वर्ष्मणोपस्पृशामि अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्यैतावती महीना सम्बभूव इति ऋग्वेदोक्तं देवी सूक्तं सम्पूर्णम् ॐ अहमित्यष्टस्य सूक्तस्य वागांभृणी ऋषिः सच्चित्सुखात्मकः सर्वगतः परमात्मा देवता द्वितीयाया ऋचो जगति शिष्टानां त्रिष्टुभछन्दः देवी माहात्म्यपाठे विनियोगः ध्यानम् ॐ सिंहस्था शशिशेखरामरकरत् प्रख्यैश्चतुर्भिर्भुजैः शङ्खं चक्रधनुः शरास्सदधति नेत्रैस्त्रिभिः शोभिता आमुक्ताङ्गदहारकङ्कणरणत् काञ्चीरणन्नूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोलसत्कुण्डला देवी सूक्तम् ॐ अहं रुद्रेभिर्वसुभिः सराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो भाविभर्म्यहमिन्द्राग्नी अहमश्विनो भा अहं सोममाहनसं विभर्म्यहं त्वष्टारमुतपूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राप्ये यजमानाय शृण्वते
अहं राष्ट्रे संगमनि वसूनां चिकितुषी प्रथमा यज्ञयानां तां मा देवा व्यदधुः पुरुत्रा भूरिस्थात्रां भूर्व्यावेशयन्तीं मयाशो अन्नमतियो विपश्यति यः प्रणीति य ईं शृणोत्युक्तम् अमन्तवो मां त उपश्रियन्ति श्रुधी सुतश्रद्धिवं ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः यं कामयेतं तमुग्रं कृणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे सर्वे हन्तवाऊ अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेश अहं सुवे पितरमस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे ततो वितिष्ठे भुवनानुविश्वो तामुं द्यां वर्ष्मणोपस्पृशामि अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्यैतावती महीना सम्बभूव इति ऋग्वेदोक्तं देवी सूक्तं सम्पूर्णम्। ॐ अहमित्यष्टस्य सूक्तस्य वागांभृणी ऋषिः सच्चित्सुखात्मकः सर्वगतः परमात्मा देवता द्वितीयाया ऋचो जगति शिष्टानां त्रिष्टुभछन्दः देवी माहात्म्यपाठे विनियोगः ध्यानम् ॐ सिंहस्था शशिशेखरामरकरत् प्रख्यैश्चतुर्भिर्भुजैः शङ्खं चक्रधनुः शरास्सदधति नेत्रैस्त्रिभिः शोभिता आमुक्ताङ्गदहारकङ्कणरणत् काञ्चीरणन्नूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोलसत्कुण्डला देवी सूक्तम् ॐ अहं रुद्रेभिर्वसुभिः सराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो भा बिभर्म्यहमिन्द्राग्नी अहमश्विनो भा अहं सोममाहनशं बिभर्म्यहं त्वष्टारमुतपूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राप्ये यजमानाय शृण्वते अहं राष्ट्रे संगमनि वसूनां चिकितुषी प्रथमा यज्ञयानां तां मा देवा व्यदधुः पुरुत्रा भूरिस्थात्रां भूर्व्यावेशयन्तीं मयाशो अन्नमतियो विपश्यति यः प्रणीति य ईं शृणोत्युक्तम् अमन्तवो मां त उपश्रियन्ति श्रुधी सुतश्रद्धिवं ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः यं कामयेतं तमुग्रं कृणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे सर्वे हन्तवाऊ अहं जनाय समदं कृणोम्यहं
द्यावा पृथिवी आविवेश अहं सुवे पितरमस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे ततो वितिष्ठे भुवनानुविश्वो तामुं द्यां वर्ष्मणोपस्पृशामि अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्यैतावती महीना सम्बभूव इति ऋग्वेदोक्तं देवी सूक्तं सम्पूर्णम्।